समर्पयामि। गणेश महाराज की जय। गणपति की बुद्धि गणपति की पुंड्राल गणपति की लक्ष्मी गणपति की पार्वती नंदन की शिवपुत्र की ओम शमकस्येक नंदस्येक पौत्रांश देहिमे गणनायक भरतुंड महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा। ओम नमो गणपतये नमो गणपतये नमः नमधपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमो नमः। गणाधिपति प्रधानं शिरसा गृह्णामि सहस्रवर्मा देवी शतमूलशता श्रीर्मे भजत अलक्ष्मीर्मे नश्यत मनसः काममागोदिं वाचः सत्यमधीमहे पशूनां लोकमण्डस्य नगश्री श्रीधांसः श्री अश्वत्थनारायणस्वामिने नमः। आभरणार्थं पुष्पं समर्पयामि तस्मादस्वादायन्त एके च भयादतः गावो हरितिरे तस्मात् पुष्पं समर्पयामि। नारायणाय नमः అలాగ అందరూ కూడా నమస్కారం చేసుకుంటూ ఓం నారాయణాయ నమః అనేసి నామస్మరణ చేస్తుండండి. ఓం నారాయణాయ నమః ఓం నరాయ నమః ఓం సౌరయే నమః ఓం చక్రపాణయే నమః ఓం జనార్దనాయ నమః ఓం శ్రీవల్లభాయ నమః ఓం జగన్మూర్తయే నమః ఓం చతుర్మూర్తయే నమః ఓం వ్యోమకేశపడంతో యత్ర రావణసావాధమక్రదా अत्रा सखाय सख्यानि दानते भद्रेषां लक्ष्मीर्निहितानि भाति। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ यदं विष्णुर्वचक्रमे त्रेधानदते पद समूढमस्य बाहुं सुरे शान्ताकारं भुजगशैलं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगे हृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पेतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं श्री अश्वत्थनारायणस्वामिने नमः। ध्यायामि सहस्रशीर्षवाहनम् ओं सहस्रशीर्षावृतः सहस्राक्ष सहस्रपादे सभूमिं विश्वदावृता अत्यदष्टदशाङ्गुले श्रीं हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमुमावः श्री अश्वत्थनारायणस्वामिने नमः। त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वं त्रिपादस्यामृतं दिवे ओम कांसो स्मिरां हिरण्यप्राकारां आर्द्रां निरन्ते नृतां दर्पयन्ते पद्मेश्वां भक्तवर्णां तामिह पक्वये पादयोः भाग्यं समर्पयामि। त्रिपादोर्ध्वरेणुरः पादोज्येह भवात्मनः ततो विश्वङ्ग्यक्रामदे शासनानसने अभि श्री ओं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवतिष्ठावधारः तां पद्मनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां वामृणे श्री अश्वत्थनारायणस्वामिने नमः। हस्तयोः अर्घ्यं समर्पयामि तस्मात् ओम आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोऽधविल्वः तस्य फलानि तपसा नदन्तु मायान्तरायाश्च भाग्या लक्ष्मीः श्री अश्वत्थनारायणस्वामिने नमः। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। ओं श्रीं हिरण्यवर्णा ओं यस्ते महिमा विश्वदर्शनितः विष्णः आवानस्मात्प्रदनासुदेः अभागस्तन्नभपरेतो अस्मितभक्रत्वादभिषस्य प्रदेतः तन्त्वामन्यो क्रतुर्जिहीराः जुहोमिते धरुणन्मध्वो अग्रमुभागुफनेध्ये धनकामं कृणोति धनुवनाशर्वा प्रतिशस्तस्य भावयते हनः वसुदेवमातरः तस्मात् मातरन्त्रियं वाचयमे सुते ॐ यत्पुरुषं जगतः प्रधान्य कल्पयन् मुखञ्चमस्य गौभाषे सा भूरोपादावुच्यते अश्वत्थनारायणस्वामिने नमः। यदा भागं कदलीफलनारिकेल लड्डूकणवेदयामि ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं यानाय स्वाहा ओं उदानाय स्वाहा ओं समानाय स्वाहा मध्ये मध्यामृतवाणीमृतमयामृताभिधानमधेवतरावमृतया भक्तवृक्षालयं पादवृक्षालयामि
राजमणि समर्पयामि वेदान्ते यक्षिते प्रजतो भूत्वा विभुजादारेत् सम्राजं च विराजं च विश्रीर्यातनो गृहे लक्ष्मीना स्वध्ययाम भेदया मातनं सृजामति सन्ततश्रीरस्तो समस्तसन्मङ्गलानि भवन्तु नित्यश्रीरस्ते नित्यमङ्गलानि भवन्तु श्री अश्वत्थनारायणस्वामिने नमः आनन्दकर्पूर नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाजमनयं समर्पयामि श्रीमद्रमारमण गोविन्द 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 ओम धारावृस्ताय समर्पयामि ओम प्रार्थयामि प्रार्थना नमस्कारान् समर्पयामि मध्ये विष्णुरूपिणे अग्रतो रुद्ररूपाय मोक्षराजाय नमो नमः बहुल युक्त प्रातःकाल विष्णुरूपिणे नमो नमः తారీఖున వచ్చే శనివారం నాడు సుబ్రహ్మణ్య చతుర్థి ఆ రోజున సమాధ ఏర్పాటు జరగాలి. అలాగే తర్వాత 5 గంటల నుంచి యథావిధిగా పూజా కార్యక్రమం 5 గంటలకి